नमस्ते प्रिय प्रेक्षकाः। अत्र चतुर्ग्रहयोगनिरूपणमेव अहं करोति। अत्र चतुर्ग्रहयोगे आगतौ ग्रहौ द्वौ शुभग्रहौ द्वौ पापग्रहौ च। शुभग्रहयोः बुध शुक्रौ, पापग्रहयोः कुज मन्दौ च आस्थाम्। योगेऽस्मिन् जातः नरः कीदृशः भवति इति कल्याणवर्मा स्वकृतौ सविस्तरं प्रतिपादयति। प्रिय प्रेक्षकाः, भवन्तः श्लोकमिमं प्रथमतया पठन्तु, अतः परमस्य व्याख्यानं च अहं करोमि। स्यान्मल्लः परपुष्टः कठिनाङ्गो युद्धदुर्मदख्यातः रमतेज सारमेयैः बुधारयमभार्गवै सहितैः। अत्र श्लोकेऽस्मिन् जातः नरः कीदृशः इति कल्याणवर्मा विशदीकरोति। योगेऽस्मिन् जातः नरः मल्लः स्यात्, सः योद्धा भवति इत्यर्थः। अस्य शारीरिकक्षमता अस्ति, सः योद्धा अस्ति, सः योद्धुम् उत्सुकः भवति इत्यर्थः। मल्लस्य युद्धकर्म एव, सः युद्धकर्मसु व्यापृतः भवति अयं नरः। पुनः सः परपुष्टः भवति, सः परेण पुष्टः भवति, सः अन्येन संवर्धितः भवति। अस्य शैशव अथवा बाल्यकाल कौमारकालाः परेण पुष्टः भवति इत्यर्थः। पुनः सः कठिनाङ्गः भवति, कठिनम् अङ्गं यस्य सः कठिनाङ्गः, सः सुबलशाली महापराक्रमी च भवति। पुनः अहं सूचितवान् श्लोकस्य आदौ मल्लः भवति, कठिनाङ्गः मल्लश्च सदा युद्धे युद्धसन्नद्धः, युद्धे जयति च, निर्दाक्षिण्यं शत्रूणां नाशं ते कुर्वन्ति। पुनः युद्धदुर्मदः भवति, सः युद्धवेलायाम् अहङ्कारयुक्तः भवति इत्यर्थः। सः मल्लः भवति, कठिनगात्रश्च भवति, अतः युद्धे सः अहङ्कारयुक्तश्च भवति इत्यर्थः। पुनः सः ख्यातः भवति, अस्य ईदृशकर्मणा अस्य ख्यातिः लभते। अत्र कराटे, कुंफु अथवा रेस्लिङ्ग्, कळरि ईदृशासु मेखलासु अस्य ख्यातिः विद्यते। तस्य मल्लत्वेन, कठिनगात्रेण, पुनः युद्धदुर्मदेन च अस्य ख्यातिः अस्ति। सः निर्दाक्षिण्यमेव स्वशत्रून् उन्मूलनाशं करोति। पुनः सः सारमेयैः साकं रमते च, अस्य श्वानशास्त्रं सम्यक् जानाति। अतः गोशास्त्रम् अस्ति, अश्वशास्त्रम् अस्ति, गोशास्त्रमस्ति। तद्वत् सः श्वानानां परिचरणे सः अत्यन्तं समर्थः भवति। अस्मिन् समाजे श्वानपरिचरणं, श्वानस्य ट्रैनिङ्ग्, शिक्षणं कर्तॄणां जनानां ख्यातिः विद्यते, महद्धनं च ते सम्पादयन्ति। एतेषु विषयेषु समर्थः भवति अस्मिन् योगे जातः इत्यर्थः। धन्यवादः।